गौरीनाथं विश्वनाथं शरण्यं भूतावासं वासुकीकण्ठभूषम् यक्षं पञ्चास्यादिदेवं पुराणं वन्दे सान्द्रानन्दसन्दोहदक्षम् युगाधीशं कमनाशं करालं गङ्गासङ्गक्लिनमूर्धनमीशम् जटाजूटाटुपरीक्षिप्तभावं महाकालं चन्द्रभालं नमामि श्मशानस्थं भूतवेतालसङ्गं नानाशस्त्रैः सङ्गशूलादिभिश्च यज्ञात्युग्राबहो लोकनाशे यस्य क्रोधोद्भूतलोकोऽस्तमेति यो भूतादिपञ्चभूतैः सृक्षुस्तन्मात्रात्मा कालकर्म स्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि यो भूतादिः पञ्चभूतैः सृक्षुस्तन्मात्रात्मा कालकर्म स्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधुन धर्मसेतुं बिभर्ति ब्रह्माद्यं श्रेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैस्तं परेशं नमामि यस्याज्ञावायववान्ति लोके ज्वलत्यग्निसविता याति तप्यंशितां सुखे तारका सङ्ग्रहश्च प्रवतन्ते तं परेशं प्रपद्ये यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि गौरीनाथं विश्वनाथं शरण्यं भूतावासं वासुकीकण्ठभूषम् यक्षं पञ्चास्यादिदेवं पुराणं वन्दे सान्द्रानन्दसन्दोहदक्षम् योगाधीशं कमनाशं करालं गङ्गासङ्गक्लिनमूर्धनमीशम् जटाजुटाटोपरीक्षिप्तभावं महाकालं चन्द्रभालं नमामि श्मशानस्थं भूतवेतालसङ्गं नानाशस्त्रैः सङ्गशूलादिभिश्च यज्ञात्युग्राबहो लोकनाशे यस्य क्रोधोद्भूतलोकोऽस्तमेति यो भूतादिपञ्चभूतैः सृक्षुस्तन्मात्रात्मा कालकर्म स्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधुन धर्मसेतुं बिभर्ति ब्रह्माद्यं श्रेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैस्तं परेशं नमामि यस्याज्ञावायववान्ति लोके ज्वलत्यग्निसविता याति तप्यंशितां सुखे तारका सङ्ग्रहश्च प्रवतन्ते तं परेशं प्रपद्ये यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि गौरीनाथं विश्वनाथं शरण्यं भूतावासं वासुकीकण्ठभूषम् यक्षं पञ्चास्यादिदेवं पुराणं वन्दे सान्द्रानन्दसन्दोहदक्षम् योगाधीशं कमनाशं करालं गङ्गासङ्गक्लिनमूर्धनमीशम् जटाजुटाटोपरीक्षिप्तभावं महाकालं चन्द्रभालं नमामि श्मशानस्थं भूतवेतालसङ्गं नानाशस्त्रैः सङ्गशूलादिभिश्च यज्ञात्युग्राबहो लोकनाशे यस्य क्रोधोद्भूतलोकोऽस्तमेति यो भूतादिपञ्चभूतैः सृक्षुस्तन्मात्रात्मा कालकर्म स्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधुन धर्मसेतुं बिभर्ति ब्रह्माद्यं श्रेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैस्तं परेशं नमामि
यस्याज्ञावायववान्ति लोके ज्वलत्यग्निसविता याति तप्यंशितां सुखे तारका संग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये तस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि गौरीनाथं विश्वनाथं शरण्यं भूतावासं वासुकीकण्ठभूषम् यक्षं पञ्चस्यादिदेवं पुराणं वन्दे सान्द्रानन्दसन्दोहदक्षम् योगाधीशं कमनाशं करालं गङ्गासङ्गक्लिनमूर्धनमीशम् जटाजुटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि श्मशानस्थं भूतवेतालसङ्गं नानाशस्त्रैः सङ्गशूलादिभिश्च व्यग्राद्युग्राबहवो लोकनाशे यस्य क्रोधोद्भूतलोकोऽस्तमेति य भूतादादिपञ्चभूतैः सिसृक्षुस्तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधुन धर्मसेतुन् बिभर्ति ब्रह्माद्यं श्रेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैस्तं परेशं नमामि यस्याज्ञावायववान्ति लोके ज्वलत्यग्निसविता याति तप्यंशितां सुखे तारका संग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये तस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि गौरीनाथं विश्वनाथं शरण्यं भूतावासं वासुकीकण्ठभूषम् यक्षं पञ्चस्यादिदेवं पुराणं वन्दे सान्द्रानन्दसन्दोहदक्षम् योगाधीशं कमनाशं करालं गङ्गासङ्गक्लिनमूर्धनमीशम् जटाजुटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि श्मशानस्थं भूतवेतालसङ्गं नानाशस्त्रैः सङ्गशूलादिभिश्च व्यग्राद्युग्राबहवो लोकनाशे यस्य क्रोधोद्भूतलोकोऽस्तमेति य भूतादादिपञ्चभूतैः सिसृक्षुस्तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधुन धर्मसेतुन् बिभर्ति ब्रह्माद्यं श्रेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैस्तं परेशं नमामि यस्याज्ञावायववान्ति लोके ज्वलत्यग्निसविता याति तप्यंशितां सुखे तारका संग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये तस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि गौरीनाथं विश्वनाथं शरण्यं भूतावासं वासुकीकण्ठभूषम् यक्षं पञ्चस्यादिदेवं पुराणं वन्दे सान्द्रानन्दसन्दोहदक्षम् योगाधीशं कमनाशं करालं गङ्गासङ्गक्लिनमूर्धनमीशम् जटाजुटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि श्मशानस्थं भूतवेतालसङ्गं नानाशस्त्रैः सङ्गशूलादिभिश्च व्यग्राद्युग्राबहवो लोकनाशे यस्य क्रोधोद्भूतलोकोऽस्तमेति य भूतादादिपञ्चभूतैः सिसृक्षुस्तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधुन धर्मसेतुन् बिभर्ति
ब्रह्माद्यं श्रेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैस्तं परेशं नमामि यस्याज्ञावायववान्ति लोके ज्वलत्यग्निसविता याति तप्यंशितां सुखे तारका संग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि गौरीनाथं विश्वनाथं शरण्यं भूतावासं वासुकीकण्ठभूषम् यक्षं पञ्चस्यादिदेवं पुराणं वन्दे सान्द्रानन्दसन्दोहदक्षम् योगाधीशं कमनाशं करालं गङ्गासङ्गक्लिनमूर्धनमीशम् जटाजुटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि श्मशानस्थं भूतवेतालसङ्गं नानाशस्त्रैः सङ्गशूलादिभिश्च व्यग्राद्युग्राबहवो लोकनाशे यस्य क्रोधोद्भूतलोकोऽस्तमेति यो भूतादादिपञ्चभूतैः सृक्षुस्तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधुन धर्मसेतुन् बिभर्ति ब्रह्माद्यं श्रेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैस्तं परेशं नमामि यस्याज्ञावायववान्ति लोके ज्वलत्यग्निसविता याति तप्यंशितां सुखे तारका संग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि गौरीनाथं विश्वनाथं शरण्यं भूतावासं वासुकीकण्ठभूषम् यक्षं पञ्चस्यादिदेवं पुराणं वन्दे सान्द्रानन्दसन्दोहदक्षम् योगाधीशं कमनाशं करालं गङ्गासङ्गक्लिनमूर्धनमीशम् जटाजुटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि श्मशानस्थं भूतवेतालसङ्गं नानाशस्त्रैः सङ्गशूलादिभिश्च व्यग्राद्युग्राबहवो लोकनाशे यस्य क्रोधोद्भूतलोकोऽस्तमेति यो भूतादादिपञ्चभूतैः सृक्षुस्तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधुन धर्मसेतुन् बिभर्ति ब्रह्माद्यं श्रेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैस्तं परेशं नमामि यस्याज्ञावायववान्ति लोके ज्वलत्यग्निसविता याति तप्यंशितां सुखे तारका संग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि गौरीनाथं विश्वनाथं शरण्यं भूतावासं वासुकीकण्ठभूषम् यक्षं पञ्चस्यादिदेवं पुराणं वन्दे सान्द्रानन्दसन्दोहदक्षम् योगाधीशं कमनाशं करालं गङ्गासङ्गक्लिनमूर्धनमीशम् जटाजुटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि श्मशानस्थं भूतवेतालसङ्गं नानाशस्त्रैः सङ्गशूलादिभिश्च व्यग्राद्युग्राबहवो लोकनाशे यस्य क्रोधोद्भूतलोकोऽस्तमेति यो भूतादादिपञ्चभूतैः सृक्षुस्तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि स्थितौ
विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधुन धर्मसेतुं बिभर्ति ब्रह्माद्यं श्रेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैस्तं परेशं नमामि यस्याज्ञा वायववान्ति लोके ज्वलत्यग्निसविता याति तप्यंशितां सुखे तारका संग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि गौरीनाथं विश्वनाथं शरण्यं भूतावासं वासुकीकण्ठभूषम् यक्षं पञ्चस्यादिदेवं पुराणं वन्दे सान्द्रानन्दसन्दोहदक्षम् योगाधीशं कमनाशं करालं गङ्गासङ्गक्लिनमूर्धनमीशम् जटाजुटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि श्मशानस्थं भूतवेतालसङ्गं नानाशस्त्रैः सङ्गशूलादिभिश्च यद्युग्रा बहवो लोकनाशे यस्य क्रोधोद्भूतलोकोऽस्तमेति यो भूतादिपञ्चभूतैः सृक्षुस्तन्मात्रात्मा कालकर्म स्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधुन धर्मसेतुं बिभर्ति ब्रह्माद्यं श्रेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैस्तं परेशं नमामि यस्याज्ञा वायववान्ति लोके ज्वलत्यग्निसविता याति तप्यंशितां सुखे तारका संग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि गौरीनाथं विश्वनाथं शरण्यं भूतावासं वासुकीकण्ठभूषम् यक्षं पञ्चस्यादिदेवं पुराणं वन्दे सान्द्रानन्दसन्दोहदक्षम् योगाधीशं कमनाशं करालं गङ्गासङ्गक्लिनमूर्धनमीशम् जटाजुटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि श्मशानस्थं भूतवेतालसङ्गं नानाशस्त्रैः सङ्गशूलादिभिश्च यद्युग्रा बहवो लोकनाशे यस्य क्रोधोद्भूतलोकोऽस्तमेति यो भूतादिपञ्चभूतैः सृक्षुस्तन्मात्रात्मा कालकर्म स्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधुन धर्मसेतुं बिभर्ति ब्रह्माद्यं श्रेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैस्तं परेशं नमामि यस्याज्ञा वायववान्ति लोके ज्वलत्यग्निसविता याति तप्यंशितां सुखे तारका संग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि।